हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 13 दिनम्। ततः परं पुनः अर्जुनः अनुवर्तते कथम् इति चेत् तत्र एतावत्पर्यन्तं तेन किम् उक्तं, पापमेव भवति अस्माकम्, अतः वयम् एतत् त्यजामः इति तस्य वादः। पुनः तेन पुनः अनुवर्तनं क्रियते कथम् इति चेत् पापमेव नास्ति, तत्र अधर्मः अपि कश्चन विद्यते इति सः वदति। अत्र इतः आरभ्य तत्र धर्माधर्मविचारः भवति। युद्धकरणेन अधर्मः कथं जायते इति सः वदति। अत्र पुनः क्रमः कश्चन दृश्यते। अत्र 38तमश्लोकादारभ्य 44 श्लोकपर्यन्तं तत्र कश्चन गणः दृश्यते, क्रमः दृश्यते। तत्र किं प्रथमं तं क्रमं वयं पश्यामः, ततः परं वयं श्लोकं पठामः। तत्र प्रथमं किं वदति, एतेषां हननेन कुलस्य नाशः भवति इति प्रथमं वदति। यदि कुलं नष्टं भवति तर्हि कुले ये धर्माः आचर्यन्ते अथवा ये धर्माः भवन्ति तेषां धर्माणामपि नाशः भवति इति वदति। पुनः कुलधर्माणां नाशे अधर्मः अभिभवति इति वदति। यदि धर्मः नष्टः भवति तर्हि अधर्मः भवति। यदि अधर्मः भवति तर्हि कुलस्त्रियः दुष्टाः भवन्ति अथवा कुलस्त्रियः प्रदुष्यन्ति इति अग्रे वक्ष्यति। ततः परं वर्णसङ्करः जायते। पुनः वर्णसङ्करेण नरकप्राप्तिः एव अग्रे भवति। तथैव अस्माकं पितॄणामपि उद्धारणं न भवति, तेषामपि पतनं भवति। एवं सः कथम् अत्र किं भवति, अत्र एतद् युद्धं कृत्वा तेषाम् हननं भवति चेत् कुलनाशः भवति, ततः धर्मनाशः भवति, एवं पुनः वर्णसङ्करः भवति, पुनः नरकप्राप्तिः भवति, पुनः पितॄणां पतनं भवति। एवं तत्सर्वम् उक्त्वा पुनः तदेव पुनः वदति, एतद् युद्धं न करणीयम् इति सः अग्रे उपस्थापयति। अस्तु, अयमेव अत्र क्रमः दृश्यते। वयं क्रमशः श्लोकं वयं पठामः। अत्र 38तमश्लोकः। यद्यप्येते न पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्। पुनः पदच्छेदः। यद्यपि एते न पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्। अत्र यद्यपि एते पुनः यनादेशसन्धिः, लोभोपहतचेतसः कुलक्षयकृतं तत्र अनुस्वारसन्धिः, दोषम् इत्यत्रापि अनुस्वारसन्धिः। अग्रे तत्र पुनः लोभोपहतचेतसः इत्यत्र समासः विद्यते। अत्र लोभेन उपहतः अथवा उपहतम् इति तृतीया तत्पुरुषसमासः। अतः लोभोपहतः अथवा लोभोपहतम् इति भवति। अत्र लोभोपहतं चेतः यस्य सः लोभोपहतचेताः। अत्र ते इति बहुवचने लोभोपहतचेतसः। पुनः तत्र कुलक्षयकृतं तत्रापि समासः विद्यते। अत्र कुलस्य क्षयः कुलक्षयः। अत्र कुलक्षयेन
कृतम् अथवा कृतः इति कुलक्षयकृतशब्दः भवति। अत्र कुलक्षयकृतः दोषः अत्र पुनः तत्र विशेषणभावः विद्यते। पुनः मित्रद्रोहे इत्यत्रापि समासः भवति। अत्र मित्राणां द्रोहः इति मित्रद्रोहः, तस्मिन् इति मित्रद्रोहे इति रूपम्। अत्र अर्थः गम्यते इति मन्ये। लोभोपहतचेतसः नाम अत्र लोभेन उपहतशब्दस्य अर्थः अत्र नष्टः, नष्टम् इति अर्थः। अत्र लोभेन नष्टं चेतः मनः, यस्य मनः लोभेन नाशितं वर्तते, तादृशमनः येषां भवति ते लोभोपहतचेतसः इति उच्यते। एतत् बहुवचने, एकवचने लोभोपहतचेताः इति एकवचनरूपम्। पुनः अत्र कुलक्षयकृतं दोषम् इत्येतत् पुनः तद् स्पष्टम् इति मन्ये। कुलक्षयकरणेन यः दोषः भवति सः दोषः इति अर्थः अत्र कुलक्षयकृतः दोषः इति। अस्तु, अत्र अन्वयं पश्यामः चेत् अत्र जनार्दन इति कृष्णस्य नाम सम्बोधने प्रयुक्तम्। अत्र हे जनार्दन, तत्र पुनः श्लोकद्वयमस्ति। एतत् श्लोकम् एकः, पुनः अग्रे एकः श्लोकः भवति, तत्र पुनः अवशिष्टभागः भवति। अत्र एतावत्पर्यन्तम् एकवारम् अन्वयं पश्यामः। अत्र पश्यन्ति इति क्रियापदं, न पश्यन्ति इति क्रियापदं तत्र वस्तुतः। अत्र के न पश्यन्ति, कानि न पश्यन्ति चेत् तत्र एते लोभोपहतचेतसः न पश्यन्ति। अत्र एते लोभाविष्टाः जनाः नाम धार्तराष्ट्राः न पश्यन्ति। किं न पश्यन्ति? दोषं न पश्यन्ति, तथा पातकमपि न पश्यन्ति। अत्र दोषं न पश्यन्ति, कीदृशदोषं? पुनः पातकमेव तत् दोषं, स दोषः वर्तते। अत्र दोषं न पश्यन्ति। कीदृशः दोषः सः? कुलक्षयकृतः दोषः। कुलस्य क्षयेन यः दोषः भवति तं दोषम् एते धार्तराष्ट्राः लोभोपहतचेतसः न पश्यन्ति। तथा मित्रद्रोहात् यत् पतनम् अथवा मित्रद्रोहः एव पतनस्य कारणं भवति, तादृशमित्रद्रोहे विद्यमानं पातकमपि न पश्यन्ति इति तत्र उच्यते। अत्र पातकं मीन्स् इट् मेक्स् देम् टु फाल् डौन्। अत्र मित्रद्रोहः पातकाय कल्पते इति अर्थः अत्र। अतः दोषः अस्ति, पातकः अस्ति, अतः दोषं पातकं च ते न पश्यन्ति इति अत्र सम्पूर्णवाक्यं भवति। अत्र पुनः यद्यपि इत्यस्ति। यद्यपि ते एतं दोषं न पश्यन्ति तथापि अग्रिमश्लोकः भवति अग्रे। अत्र अग्रिमश्लोकमपि एकवारं पठामः। 39तमः श्लोकः। कथं न ज्ञेयम् अस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। अत्र पुनः पदच्छेदः। कथं न ज्ञेयम् अस्माभिः पापात् अस्मात् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिः जनार्दन। अत्र पुनः कथम् अनुस्वारसन्धिः, ज्ञेयम् अस्माभिः तत्र न कोऽपि सन्धिः। पुनः पापात् अस्मात् अत्र पुनः जष्ट्वसन्धिः, पुनः अस्मात् निवर्तितुम् अनुनासिकसन्धिः, पुनः कुलक्षयकृतम् अनुस्वारसन्धिः, दोषं प्रपश्यद्भिः पुनः अनुस्वारसन्धिः,
प्रपश्यद्भिर्जनार्दन इत्यत्र विसर्गस्य रेफादेशः। अत्र पदानि सर्वाणि अपि परिचितानि एव। अत्र अन्वयं पश्यामः चेत् हे जनार्दन यद्यपि एते न पश्यन्ति, एतत् पूर्वतनश्लोकात्, तथापि एतस्य अध्याहारः क्रियते, यतः यद्यपि इत्यस्य अन्वयकरणार्थं। पुनः अत्र अवशिष्टं वाक्यम् अस्मात् श्लोकात् भवति। अस्मिन् श्लोके अस्ति इति क्रियापदस्य अध्याहारः क्रियते। किम् अस्ति अथवा अत्र कर्तृपदं किं, ज्ञेयम् इत्येव तत्र कर्तृपदं भवति। अत्र ज्ञेयं न अस्ति, ज्ञेयं नास्ति। अत्र कथम् इत्येतद् अग्रे पश्यामः। केन ज्ञेयम् अथवा कैः ज्ञेयं चेत् अस्माभिः ज्ञेयम्। अत्र अस्माभिः इत्यस्य विशेषणं प्रपश्यद्भिः। अत्र वयं कीदृशाः अथवा अस्माभिः कीदृशैः अस्माभिः नाम प्रपश्यद्भिः अस्माभिः। अत्र किं प्रपश्यद्भिः, अत्र प्रपश्यद्भिः पुनः यत्र शत्रुप्रत्ययान्तरूपम् एतत्, तस्य तृतीया बहुवचनरूपं प्रपश्यद्भिः इति। अत्र किं प्रपश्यद्भिः अस्माभिः इत्युक्ते अत्र दोषं प्रपश्यद्भिः अस्माभिः। अत्र कुलक्षयकृतं दोषम्, एतत् पुनः दोषस्य विशेषणं भवति। कुलक्षयकृतं दोषं प्रपश्यद्भिः अस्माभिः न ज्ञेयम्। अस्माभिः ज्ञेयम्। अत्र तर्हि अस्माभिः किं ज्ञेयम् इति चेत् तत्र उत्तरं तु अस्मात् पापात् निवर्तितुम् अस्माभिः न ज्ञेयम् इति अत्र अन्वयः। अस्मात् पापात् मोक्षं प्राप्तुम् अस्माभिः कथं न ज्ञेयम्, एवम् अत्र अन्वयः भवति। अत्र एकवारं पूर्णवाक्यम् एकवारं पश्यामः। अत्र यद्यपि एते तं दोषं न पश्यन्ति, तथापि वयं तत्र दोषः अस्ति इति वयं जानीमः। अतः वयं तस्मात् दोषात् मोक्षं प्राप्तुम् अथवा बहिः निवर्तितुं वयं किमर्थं प्रयत्नं न कुर्मः इति अत्र तात्पर्यम्। ते दोषं ज्ञात्वा वा अज्ञात्वा, वस्तुतः ते अज्ञात्वा कुर्वन्ति। वयं तु अत्र दोषः अस्ति इति अस्माभिः ज्ञायते, तर्हि किमर्थं तस्य अनुकरणम् इति अत्र वस्तुतः तात्पर्यम्। अत्र प्रपश्यद्भिः इत्यत्र प्रा इति उपसर्गः, अत्र वस्तुतः प्रकर्षेण पश्यद्भिः इति अत्र उत्तरम् उच्यते। वस्तुतः अत्र पश्यामः चेत् यद्यपि एते न पश्यन्ति, परन्तु अस्माभिः प्रकर्षेण अयं दोषः अस्माभिः दृश्यते। तर्हि तस्मात् दोषात् अथवा तेन दोषेण जायमानात् पापात् निवर्तितुं प्रयत्नः अस्माभिः किमर्थं न करणीयः इति अत्र तात्पर्यं वर्तते। मम प्रश्नः भावस्य विषये किञ्चित् व्याकरणविषये अस्ति। 37तमे श्लोके चतुर्थपादे सुखिनः श्याम माधव अस्ति किल महोदय? चतुर्थपादे सुखिनः श्याम माधव। अत्र सुखिनः श्याम विकल्पेन विसर्जनीयस्य सः अस्ति इति मया श्रुतमासीत्। सर्वेषु कालेषु तदपि सन्धिरूपेण स्वीकृत्य वक्तव्यं वा इति मम सन्देहः। सत्वं वैकल्पिकं भवति। सुखिनः श्याम अथवा सुखिनः श्याम। सन्धि नाम किं भवति महोदय? सत्त्वसन्धिः एव उच्यते वस्तुतः। अत्र क्रमः एवम्। आमाम्, अत्र सत्त्वमेव भवति खलु। धन्यवादः। परन्तु वस्तुतः यदा पारायणं वयं कुर्मः, वस्तुतः तत्र सकारः एव श्रूयते।
आम् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव सुखिनः स्याम तथैव उच्यते तत् आम् सर्वत्र एवं यत्र शकारः सकारः शकारः तत्र सर्वत्र शास्त्रविधिमुत्सृज्य अत्र च्युत्वमपि याड् भवति तद् अग्रे भवति परन्तु तत्र वस्तुतः सकारादेशः नित्यं भवति पारायणे सकारादेशे आमाम् धन्यवादाः अस्तु that is all for today. Thank you all for watching this video online. If you have any queries or if you have anything to share, you can post them in the comment section below. If you like to join the live sessions, you can use the link given in the description to register for the course. Make sure that you meet the prerequisites of this course. And if you like this video, please like and share this video with the others. And let us meet in the next session. Dhanyavadaha.